येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ताः ಭಜಂತೆ ಮಾಂ ದೃಢವ್ರತಾಃ. ಯಾರ ಪಾಪಗಳು ಅವರ ಪುಣ್ಯಕರ್ಮಗಳಿಂದಾಗಿ ನಾಶವಾಗಿವೆಯೋ ಅಂತಹ ಜನರು ದ್ವಂದ್ವಮೋಹಗಳನ್ನು ದಾಟಿ ದೃಢವಾದ ಶ್ರದ್ಧೆಯಿಂದ ನನ್ನನ್ನು ಭಜಿಸುತ್ತಾರೆ. But those men of virtuous deeds whose sins have been destroyed are freed from the delusion of duality. They worship me steadfastly. येषां त्वन्तगतं पापं येषां त्वन्तगतं पापं येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां जनानां पुण्यकर्मणां जनानां पुण्यकर्मणां येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ताः ते द्वन्द्वमोहनिर्मुक्ताः ते द्वन्द्वमोहनिर्मुक्ताः भजन्ते मां दृढव्रताः भजन्ते मां दृढव्रताः भजन्ते मां दृढव्रताः ते द्वन्द्वमोहनिर्मुक्ताः भजन्ते मां दृढव्रताः ते द्वन्द्वमोहनिर्मुक्ताः भजन्ते मां दृढव्रताः ते द्वन्द्वमोहनिर्मुक्ताः भजन्ते मां दृढव्रताः येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ताः भजन्ते मां दृढव्रताः येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ताः भजन्ते मां दृढव्रताः येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ताः ಭಜಂತೆ ಮಾಂ ದೃಢವ್ರತಾಃ. ಧನ್ಯವಾದ. ನಮಸ್ಕಾರ. ಶುಭವಾಗಲಿ.